ओम नमो भगवते वासुदेवाय। श्रीमद्वाल्मीकिरामायणम् आरण्यकाण्डं सप्तदश सर्गः। शूर्पणखा भावविष्करणं कृताभिषेको रामस्तु सीता सौमित्रिरेव च तस्मात् गोदावरीतीरात् ततो जग्मुस्वमाश्रमम् आश्रमं तम् उपागम्य राघवः सकलक्ष्मणः कृत्वा पौर्वाह्निकं कर्म पर्णशालामुपागमत् उवास सुखितस्तत्र पूज्यमानो महर्षिभिः लक्ष्मणेन सह भ्रात्रा चकार विविधा कथाः स रामपर्णशालायाम् आसीनः सह सीतया विरराज महाबाहुः चित्रया चन्द्रमा इव तदासीनस्य रामस्य कथा संसक्तचेतसः तं देशं राक्षसी काचित् आजगाम यदृच्छयाम् साधु शूर्पणखा नाम दशग्रीवस्य रक्षसः भगिनी राममासाद्य ददर्श त्रिदशोपमं सिंहोरस्कं महाबाहुं पद्मपत्रनिवेक्षणम् आजानुबाहुं दीप्तास्यम् अतीव प्रियदर्शनं गजविक्रान्तगमनं जटामण्डलधारिणं सुकुमारं महासत्वं पार्थिवव्यञ्जनान्वितं राममिन्दीवरश्यामं कन्दर्पसदृशप्रभं बभूवेन्द्रोपमं दृष्ट्वा राक्षसी काममोहिता सुमुखं दुर्मुखी रामं वृत्तमध्यं महोदरी विशालाक्षं विरूपाक्षीं सुकेशं ताम्रमूर्धजां प्रीतिरूपं विरूपासां सुस्वरं भैरवस्वरां तरुणं दारुणावृद्धा दक्षिणं वामभाषिणीं न्यायवृत्तं सुदुर्वृत्तां प्रियमप्रियदर्शना शरीरज समाविष्टां राक्षसी वाक्यमब्रवीन् जटितापसरूपेण सभार्य शरचाभद्रन् आगतस्त्वम् इमं देशं कथं राक्षससेवितं किमागमनकृत्यं ते तत्त्वमाख्यातुमर्हसि एवमुक्तस्तु राक्षस्यां शूर्पणख्या परन्तपः ऋजुबुद्धितया सर्वम् आख्यातुम् उपचक्रमे अनृतं न हि रामस्य कदाचिदपि सम्मतं विशेषेणाश्रमस्तस्य समीपे स्त्रीजनस्य च आसीत् दशरथो नाम राजा त्रिदशविक्रमः तस्याहमग्रजपुत्रः रामो नाम जनैश्रुतः भ्रातायं लक्ष्मणो नाम यवीयान्मामनुव्रतः इयं भार्या च वैदेही मम सीतेति विश्रुता नियोगात्तु नरेन्द्रस्य पितुर्मातुश्च यन्त्रितः धर्मार्थं धर्मकाङ्क्षी च वनं वस्तुमिहागतः त्वां तु वेदितुमिच्छामि कथ्यतां कासिकस्य वां न हि तावन्मनोज्ञाङ्गी राक्षसी प्रतिभासि मे इह वा किं निमित्तं त्वम् आगता ब्रूहि तत्त्वतः साब्रवीत् वचनं श्रुत्वा राक्षसी मदनार्दिता श्रूयतां राम वक्ष्यामि तद्वार्तं वचनं मम अहं शूर्पणखा नाम राक्षसी कामरूपिणी अरण्यं विचरामीदं एका सर्वभयङ्करां रावणो नाम मे भ्राता बलीयान् राक्षसेश्वरः वीरो विश्रवसः पुत्रः यदि ते श्रोत्रमागतः
प्रवृद्धनिद्रच्च सदा कुम्भकर्णो महाबलः विभीषणस्तु धर्मात्मा न तु राक्षसचेष्टितः प्रख्यातवीर्यौ चरणे भ्रातरौ करदूषणौ तानकं समतिक्रान्तां रामत्वा पूर्वदर्शनात् समुपेतास्मि भावेन भर्तारं पुरुषोत्तमम् अहं प्रभावसम्पन्नां स्वच्छन्दबलगामिनीं चिराय भव मे भर्तां सीतया किं करिष्यसि विकृता च विरूपा च न चेयं सदृशी तव अहमेवानुरूपा ते भार्यारूपेण पश्य माम् इमां विरूपामसतिं करालां निर्नतोदरीम् अनेन सह दे भ्रात्रां भक्षयिष्यामि मानुषीं ततः पर्वतशृङ्गानि वनानि विविधानि च पश्यन् सह मया कान्त दण्डकान् विचरिष्यसि इत्येवमुक्तकाकुत्स्थः प्रहस्य मदिरेक्षणाम् इदं वचनमारेभे वक्तुं वाक्यविशारदः इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायाम् आरण्यकाण्डे शूर्पणखा भावाविष्करणं नाम 17 सर्गः। श्रीदाशरथाय विद्महे सीतावल्लभाय धीमहि तन्नो राम प्रचोदयात्। जानकीकान्तस्मरणं जय जय राम राम।